ग्रामे नगरे समस्तराष्ट्रे रचयेम संस्कृत भवनम् सोदर सोदरी भावबन्धुरम् मातृप्रेमतो बहुजनरुचिरम् वचनललितम्। पूज्य चरणाः बाबा रामदेव महाभागाः अत्र आगच्छन्तः सन्ति। सर्वेपि उत्थाय कृपया तेषां कृते गौरवं दद्मः। अस्माकं सौभाग्यम् एतस्मिन् शुभे सायंकाले पतंजलि योगपीठस्य गुरवः हरिद्वारे निवसन्ति, परन्तु आभारतं चक्रवत् पर्यटनं कुर्वन्ति। तादृशाः महन्तः अत्र उपस्थिताः सन्ति। योगगुरु बाबा रामदेव महाभागाः। बाबा रामदेव महाभागस्य परिचयः अत्र मया करणीयः इति नास्ति, परन्तु संस्कृत भारत्याः कार्यक्रमे जनपद सम्मेलन कार्यक्रमे अस्माभिः प्रार्थना कृता। तदा ते अनुक्षणम् अहं बेंगलूरु आगच्छन् अस्मि कार्यक्रमार्थं, किञ्चित् कालम् अहं संस्कृत कार्यक्रमार्थम् आगन्तुम् इच्छामि वाञ्छामि इति ते उक्तवन्तः। अस्माकं सौभाग्यं गिरिनगरस्य बेंगलूरु महानगरस्य संस्कृत कार्यकर्तॄणां संस्कृत जनानां सौभाग्यमिति अहं चिन्तयामि। एकमेव तेषां विषये उक्त्वा अहं ते अस्मान् आशिषा अनुगृह्णन्तु इति प्रार्थये। मीरत् मध्ये इदानीं 6 वर्षेभ्यः पूर्वं संस्कृत भारत्याः अखिल भारतीयम् अधिवेशनम् आसीत्। यस्मिन् अधिवेशने भारतस्य सर्वेभ्यः अपि राज्येभ्यः 1000 प्रतिनिधयः उपस्थिताः आसन्। तादृश सम्मेलनार्थं बाबा रामदेव महोदयः तत्र उपस्थितः आसीत्। तत्र सः उक्तवान्, संस्कृत कार्यक्रमः एषः। बहुशः तस्मिन् कार्यक्रमे 10,000 जनाः सम्मिलिताः आसन्। मीरत् महानगरस्य जनाः सार्वजनिकाः। तान् सर्वान् उद्दिश्य सः संस्कृतेन भाषणम् अकरोत्। सः स्मृतवान्, गुरुकुले मया संस्कृतम् अधीतं, तस्य परिणामतः अत्र देशे सर्वत्र सञ्चारं करोमि। संस्कृत भारत्याः कार्यं दृष्ट्वा संस्कृत अभिमानिनां संस्कृत आसक्तानां जनान् दृष्ट्वा मम प्रेरणा भवति, मयापि संस्कृतेन वक्तव्यमिति। एवं बाबा रामदेव महोदयः गतेभ्यः बहुभ्यः वर्षेभ्यः संस्कृत भारत्याः कार्ये योगदानं, तस्य योग विद्यापीठद्वारा तस्य विविधाः सार्वजनिक संस्थाः सांस्कृतिक संस्थाः सन्ति। तासां सर्वासामपि संस्थानां सहायेन सः संस्कृत कार्यमपि मयापि करणीयं, योग संस्कृत उभयकार्यमपि मया क्रियते इति सः तदा एव अस्मान् आशिषा अनुगृहीतवान् आसीत्। सौभाग्यमत्र आगतवान् अस्ति। 500 जिल्ला सम्मेलनानि अस्मिन् वर्षे चलन्ति, जनपद सम्मेलनानि। सर्वसम्मेलनेषु अपि तेषां सहयोगः अपेक्षितः इति अस्माभिः प्रार्थना कृता। तदपि तैः अङ्गीकृतम्। एतत् सर्वमपि संस्कृतस्य सौभाग्यं, संस्कृत अभिमानिनां कार्यकर्तॄणां सौभाग्यमिति अहं चिन्तये। इदानीम् अहं बाबा रामदेव महोदयं प्रार्थये अस्मान् उद्दिश्य आशिषा अनुगृह्णातु इति। सर्वेभ्यः प्रथमतः प्रणमामि। भवन्तः सर्वेपि संस्कृत प्रेमिणः, संस्कृतं गौरवं प्रयच्छन्ति, संस्कृतं मानं प्रयच्छन्ति। यतोहि संस्कृत भाषा ईश्वरस्य भाषा वर्तते। सर्वापि भाषा मनुष्यस्य भाषा, कन्नड़ भाषा, तेलुगु, तमिल, हिंदी भाषा, गुजराती, मराठी, मलयालम, आंग्ल भाषा, रशियन, फ्रेंच, डच, सर्वापि भाषाः मनुष्यस्य भाषाः वर्तन्ते। केवलं
एकं संस्कृतम् एव ईश्वरस्य भाषा वर्तते। एवं तु ईश्वरः सर्वं जानाति। वयं किमपि वदामः, न केवलं वदामः, वयं किमपि विचारयामः, ईश्वरः सर्वमपि विजानाति अस्माकं मनसि किमस्ति। वयं यदि किमपि वदामः, कस्याम् अपि भाषायां वदामः, सर्वम् अपि ईश्वरः अवगच्छति, जानाति। परम् ईश्वरस्य का भाषा? भाषा इति नाम संस्कृतस्य। सृष्ट्यादौ मनुष्यः कथम् अस्मिन् संसारे वर्तयेत्, कथं कार्यं कुर्यात्, किं कुर्यात्, किं न कुर्यात्। अद्य वयं कंप्यूटर यंत्रम् अथवा द्विचक्रिका यंत्रम्, कारयंत्रम्, किमपि आपणात्, बाजार से किमपि वयम् आनयामः, हम कुछ भी लेके आते हैं, तस्मिन् तस्य मार्गदर्शनं भवति, एतस्य प्रयोगं कथं करणीयम्, तथा सृष्टेः उपयोगः कथं करणीयम्, अस्मिन् संसारे कथं निवसनीयम्, कः ज्ञापितवान्, कस्यां भाषायां ज्ञापितवान्। तो वेदः ईश्वरस्य संविधानं वर्तते। एकं संविधानं भवति राजनैतिकं संविधानं, यथा भारते अस्ति, सर्वेषु राष्ट्रेषु एवमेव अस्ति। परम् ईश्वरस्य संविधानं यत् वेद निगद्यते, वेद संस्कृत भाषायां सृष्ट्यादौ ऋषीणाम् आत्मनि, अग्नि वायु आदित्य गिर आदि ऋषीणाम् आत्मनि ईश्वरः प्रेरणां दत्तवान्। तस्य प्रेरणायाः का भाषा? संस्कृत भाषा। संस्कृत भाषा शाश्वती की भाषा वर्तते, सार्वकालिक की भाषा वर्तते, नित्या भाषा वर्तते। यथा अस्मिन् सृष्टौ अग्नि शब्दः अस्माभिः प्रयुज्यते, गतसृष्टौ अग्रस्मिन् अपि सृष्टौ यदा यदापि सृष्टि भविष्यति तदा तदा शब्दाः भविष्यन्ति। वैदिकाः शब्दाः नित्याः शब्दाः सन्ति, यतोहि ईश्वरस्य ज्ञानं नित्यम्। ईश्वरस्य भाषा वर्तते संस्कृत भाषा। एतत् गौरवम्। यदि वयं संस्कृतं वदामः, एतत् गौरवम् अस्ति। ईश्वरेण सह सद्येव संपर्कः सम्पद्यते संस्कृत भाषया। अन्यत् अस्माकं संस्कृति वेद, उपनिषद, दर्शन, वेदांग, व्याकरणादि सर्वमपि अस्माकं ज्ञानं विज्ञानं संस्कृते। संस्कृतं न केवलं भाषा, आंग्ल भाषा वर्तते। तमिल, तेलुगु, कन्नड़, मलयालम, मराठी, हिंदी, अन्यापि आंग्ल, फ्रेंच, डच सर्वापि भाषा मातृभाषा वर्तते। संस्कृतं न केवलं भाषा, संस्कृत भाषायाम् अपरा परा विद्या, सर्वापि विद्या संस्कृत भाषायां वर्तते। केवलं संस्कृतं पठित्वा सर्वमपि अवगन्तुमर्हति, स विद्वान् भवितुमर्हति, वैद्य भवितुमर्हति, अभी सर्वमपि भवितुमर्हति। देवत्वं गच्छति, ऋषित्वं प्राप्नोति। कया? संस्कृत भाषया। न केवलं संस्कृतं भाषा वर्तते, संस्कृते सर्वम् अपि प्रतिष्ठितम्। ज्ञानं विज्ञानं सर्वमपि ब्रह्माण्डम्। एतादृशी भाषा वर्तते। एतादृशी भाषा संस्कृतं तत् भवन्तः पठन्ति, अवगच्छन्ति, स्वकीयान् बालकान् पाठयन्ति। सौभाग्यम्। भगवतः ईश्वरस्य विशेष कृपा वर्तते भवत्सु।
भवन्तः संस्कृतं स्वयं पठन्ति, बालकान् पाठयन्ति। वर्तमान भारते एवं तो भारतवर्षं संस्कृतस्य संस्कृतेः भारतं परं वर्तमान युगे यदा संस्कृतस्य पतनम् अभूत्, संस्कृतस्य उत्थाने, संस्कृतस्य प्रचार कार्ये सर्वेपि संस्कृतं वदन्तु, संस्कृतं पठन्तु, संस्कृतम् अवगच्छन्तु। एतस्मिन् कार्ये अक्षरम् इति संस्था, संस्कृत भारती इति संस्था बहु महत् कार्यं कृतवान्। तदर्थम् अहं धन्यवादं प्रयच्छामि। एतस्मिन् ऋषिकार्ये, एतस्मिन् संस्कृतेः कार्ये येऽपि प्रयतन्ति, पुरुषार्थं कुर्वन्ति, तेभ्यः न केवलं धन्यवादं प्रयच्छामि, तेभ्यः प्रणमामि। ते ऋषिरूपाः सन्ति, ते ऋषि संस्कृतेः प्रतिनिधिनः सर्वेपि बहु कार्यं कुर्वन्ति। अहं तो पंडित चमुकेश्वरं शास्त्रीं महोदयं विजानामि, शास्त्रिणं बहुधा मिलितवान्। ते आचार्यकुलेपि आगच्छन्ति हरिद्वारे, सर्वस्मिन् भारतेपि बहु पुरुषार्थं कुर्वन्ति। मान्यवराः चान्दकिरण सरोजा महाभागापि तेपि अस्माभिः सह बहु साहाय्यं कुर्वन्ति, यत् वयं प्रयतामः संस्कृतार्थम्। अत्र अहं दिनेश कामत महाभागमपि धन्यवादं प्रयच्छामि। सत्यनारायण महाभागः अस्माकं चक्रवर्ती सूलिबले, एतेपि युवानः राष्ट्रार्थं सर्वमपि त्यक्त संकल्पाः। विद्याभूषण महाभागः एते संगीतेपि संस्कृते अपि बहु प्रयत्नं कुर्वन्ति। किरण महोदय सर्वेपि राघवेन्द्रादि सर्वेभ्यः अहं प्रणमामि। अद्य तो मम कार्यं समयम् अल्पीय समय, बहुत थोड़ा सा समय था। अस्मिन् स्वल्पीयसे समयेपि अस्माकं गुरुकुलस्य श्रेष्ठ विद्वान् अस्माकं पुत्रवत् यम् अहं वात्सल्यं करोमि, स सिद्धार्थ माम् अवादीत् यद्भो संस्कृत भारत्याः कार्यकर्तारः वञ्चन्ति, यत् अहम् अत्र आगच्छेयम्। तो अधुना अहं विमानपत्तने गच्छामि। विमानपत्तनं प्रति गच्छन् अभवम्, मार्गे एतत् कार्यक्रमः प्रचलति इति श्रुत्वा अत्र भवताम् एतावती संख्यां दृष्ट्वा केवलं संख्या मूल्यांकनं न भवति, परं संख्यापि अति विशिष्टा वर्तते। अत्र भवन्तः संस्कृत अनुरागिणः सर्वेपि। अहम् एकम् एव वार्तां कथित्वा अधुना विरमामि। जनाः कथयन्ति संस्कृतस्य किं गौरवं, संस्कृतं पठित्वा कोऽपि विश्वे प्रतिष्ठां न प्राप्तुं शक्नोति इति अहं शृणोमि स्म। यदा हम गुरुकुले आसम, जब मैं गुरुकुल में पढ़ता था, तब ये बात सुनता था कि संस्कृत पढ़ के कोई विश्व में प्रतिष्ठा नहीं प्राप्त कर सकता। हम भवतां सम्मुखे हम अस्मि। अहम आधुनिकीं शिक्षां त्यक्त्वा गुरुकुले आगाम, यतपि अहम् अद्य अस्मि संस्कृतेनैव अस्मि, संस्कृत कारणेनैव अस्मि। यदमपि यत् किमपि अहम् अकार्षं, यत् किमपि अहं कृतवान् संस्कृतेनैव कृतवान्। मम संस्कृतं जीवनं, मम प्राणभूत संस्कृतं, सर्वमपि संस्कृतं। यत् किमपि अस्ति अस्मिन् जगति सत्यं, तत् सर्वमपि संस्कृतेनैव अस्ति। न केवलं मम जीवने, अस्मिन् ब्रह्मांडे यत् किमपि सत्यम् अस्ति, यत् किमपि संस्कृतम् अस्ति, यत् सर्वं सत्ये प्रतिष्ठितं, संस्कृतं सत्ये प्रतिष्ठितं, संस्कृते सत्ये प्रतिष्ठितं। एतावती महिमा अस्ति संस्कृतस्य। अहम् अधुना यतोहि
गन्तव्यमस्ति, अन्यथा तो मद्विषय अधिकम् आलपनस्य इच्छा अभूत्, परम् अधुना गच्छामि, एतदेव कथित्वा गच्छामि यत् यदा राष्ट्रे चुनाव इति अभूत् तदा एवं कथयन्ति स्म, अच्छे दिन आएंगे। तो योग के तो अच्छे दिन आ गए, अब संस्कृत के भी अच्छे दिन आएंगे। संस्कृतस्य अपि सुदिनः आगमिष्यन्ति, सुदिनानि आगमिष्यन्ति। यतो हि सर्वमपि अहं यत् अवादिशं सत्यं संस्कृतं, सत्यं सर्वम् अपि संस्कृते वर्तते। अधुना अस्माभिः आचार्यकुलं प्रचाल्यते, सर्वस्मिन् अपि देशे वयम् आचार्यकुलस्य प्रतिष्ठां करिष्यामः। अधुना विद्यालयेषु पाठ्यक्रमः वर्तते, तस्मिन् पाठ्यक्रमे एकं नवीनं पाठ्यक्रमं निमापयिष्यामः। तस्मिन् बाल्यकालतः LKG UKG प्रथमकक्षातः 12 कक्षा पर्यन्तं संस्कृतम् अनिवार्यं करिष्यामः। तेन बालकानां सर्वाङ्गीण विकासः भविष्यति, तेषाम् अभ्युदय निःश्रेयसं सिद्धं भविष्यति, ते पूर्ण जागृताः समर्थाः भविष्यन्ति। एतदेव कथित्वा भवन्तः यत्किमपि कुर्वन्ति तत् सर्वमपि ईश्वरस्य कार्यं वर्तते, ऋषीणां कार्यं वर्तते, राष्ट्रस्य कार्यं वर्तते। अस्मिन् ईश्वरस्य कार्ये, राष्ट्रकार्ये, ऋषीणां कार्ये येऽपि प्रयतन्ति ते सर्वेपि ऋषयः एव सन्ति। जो भी इस ईश्वरीय कार्य में, राष्ट्र कार्य में, इस ऋषि कार्य में सहयोग कर रहे हैं, वो सभी ऋषि तुल्य हैं, सब ऋषियों के ही प्रतिनिधि हैं। तेभ्य सर्वेभ्य हम प्रणमामि, आप सबको भी पुनः प्रणमामि। सर्वेभ्यो नमः। सर्वेपि संस्कृतं वदन्तु, संस्कृतं पठन्तु। वदतु संस्कृतं, वेगेन वदतु, वदतु संस्कृतं, पठतु संस्कृतं। सर्वमपि संस्कृतं संस्कृतं संस्कृतं, संस्कृतेनैव सर्वं संस्कृतं भविष्यति इति आकांक्षे प्रणमामि। ओम।